मंत्र कानों से गुजरते ही आपके घर से भूत प्रेत और शत्रु दुम दबाकर भाग निकलेंगे। भक्तों, अगर आपके सुख शांति को किसी की नजर लग गई है, आपके घर में नकारात्मक शक्तियों का वास हो चुका है, तो आज ब्रह्म बगलामुखी का यह वज्र ज्वाला मंत्र आपके लिए रामबाण सिद्ध होगा। क्योंकि कहते हैं माता बगलामुखी एक ऐसी देवी है जो कम प्रयास में ही अपने भक्त की भक्ति से प्रसन्न होकर उन्हें वरदान देने चली आती है। इसलिए इन्हें प्रसन्न करना अत्यंत ही सरल है। इस मंत्र की शक्ति ऐसी है कि एक बार जागृत होते ही शत्रु के सर पर महाप्रलय भयंकर एक जोरदार वार करती है। जो भी मनुष्य अपने जीवन काल में किन्हीं एक बार यह मंत्र बजाकर सुन लेता है तो उसके घर में वास करने वाले अदृश्य तंत्र बाधा समेत दुष्ट काली शक्ति और शत्रु भागते हुए नष्ट हो जाते हैं। यदि आपके रास्ते में कोई दुष्ट इंसान बार बार अवरोध उत्पन्न कर रहा है तो ऐसे मानव रूपी कंटक को जड़ से उखाड़ फेंकेगा यह ब्रह्म बगलामुखी मंत्र, जो वज्र के समान कठोर और वायु के समान तीव्र है। भूत प्रेत चुड़ैल मसान शक्ति और नकारात्मक ऊर्जा को भी नष्ट कर देती है। यदि आपको लगता है कि कोई आपके संतानों को हानि पहुंचाना चाहता है तो अपने बच्चों के लिए इसका प्रयोग करके देखना, पता लग जाएगा। जिसकी भी बुरी दृष्टि लगी होगी वह अंधा हो जाएगा, और यदि किसी काले साये का प्रकोप है तो वह भी समाप्त हो जाएगा। आपके जीवन परिवार से दुख और पीड़ा हमेशा के लिए गायब हो जाएगा। भक्तों, इसके लिए क्या करना होगा? केवल आपको इसे नियमित रूप से अपने मोबाइल फोन में चलाकर छोड़ देना है। ऐसा करते समय ध्यान रहे कि इसका स्वर आपके कानों तक अवश्य पहुंचे और केवल 14 दिन करना है। और यदि आप इसे दिन में 2 बार से ज्यादा बजाते हैं तो आपके भीतर इस मंत्र की दिव्य शक्ति प्रवेश करके आपको अत्यंत ही शक्तिशाली बना देगी। इससे होगा ये कि आपको कोई भी आम इंसान हरा नहीं सकेगा, और यदि आप वृद्ध इंसान है तो आपको शारीरिक बल के साथ साथ आपकी आयु में भी वृद्धि हो जाएगी। बस मंत्र चलने से पहले अपनी मन की इच्छा जरूर से बता देना। तो चलिए इस मंत्र का श्रवण कर लेते हैं। ॐ क्रीं त्रीं दुष्ट विनाशिनी बगलामुखी ब्रह्म शक्ति प्रज्वलितं नमः। ॐ क्रीं त्रीं दुष्ट विनाशिनी बगलामुखी ब्रह्म शक्ति प्रज्वलितं नमः। ॐ क्रीं त्रीं दुष्ट विनाशिनी बगलामुखी ब्रह्म शक्ति प्रज्वलितं नमः। ॐ क्रीं त्रीं दुष्ट विनाशिनी बगलामुखी ब्रह्म शक्ति प्रज्वलितं नमः। ॐ क्रीं त्रीं दुष्ट विनाशिनी बगलामुखी ब्रह्म शक्ति प्रज्वलितं नमः। ॐ क्रीं त्रीं दुष्ट विनाशिनी बगलामुखी ब्रह्म शक्ति प्रज्वलितं नमः। ॐ क्रीं त्रीं दुष्ट विनाशिनी बगलामुखी ब्रह्म शक्ति प्रज्वलितं नमः। ॐ क्रीं त्रीं दुष्ट विनाशिनी बगलामुखी ब्रह्म शक्ति प्रज्वलितं नमः। ॐ क्रीं त्रीं दुष्ट विनाशिनी बगलामुखी ब्रह्म शक्ति प्रज्वलितं नमः। ॐ क्रीं त्रीं दुष्ट विनाशिनी बगलामुखी ब्रह्म शक्ति प्रज्वलितं नमः। ॐ क्रीं त्रीं दुष्ट विनाशिनी बगलामुखी ब्रह्म शक्ति प्रज्वलितं नमः। ॐ क्रीं त्रीं दुष्ट विनाशिनी बगलामुखी ब्रह्म शक्ति प्रज्वलितं नमः। ॐ क्रीं त्रीं दुष्ट विनाशिनी बगलामुखी ब्रह्म शक्ति प्रज्वलितं नमः। ॐ क्रीं त्रीं दुष्ट विनाशिनी बगलामुखी ब्रह्म शक्ति प्रज्वलितं नमः। ॐ क्रीं त्रीं दुष्ट विनाशिनी बगलामुखी ब्रह्म शक्ति प्रज्वलितं नमः। ॐ क्रीं त्रीं दुष्ट विनाशिनी बगलामुखी ब्रह्म शक्ति प्रज्वलितं नमः। ॐ क्रीं त्रीं दुष्ट विनाशिनी बगलामुखी ब्रह्म शक्ति प्रज्वलितं नमः। ॐ क्रीं त्रीं दुष्ट विनाशिनी बगलामुखी ब्रह्म शक्ति प्रज्वलितं नमः। ॐ क्रीं त्रीं दुष्ट विनाशिनी बगलामुखी ब्रह्म शक्ति प्रज्वलितं नमः। ॐ क्रीं त्रीं दुष्ट विनाशिनी बगलामुखी ब्रह्म शक्ति प्रज्वलितं नमः। ॐ क्रीं त्रीं दुष्ट विनाशिनी बगलामुखी ब्रह्म शक्ति प्रज्वलितं नमः। ॐ क्रीं त्रीं दुष्ट विनाशिनी बगलामुखी ब्रह्म शक्ति प्रज्वलितं नमः। ॐ क्रीं त्रीं दुष्ट विनाशिनी बगलामुखी ब्रह्म शक्ति प्रज्वलितं नमः। ॐ क्रीं त्रीं दुष्टविनाशिनी बगलामुखी ब्रह्मशक्ति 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 प्रज्वलितं नमः।